षट्पञ्चाशत् सर्गः लङ्कातः समुत्पतनम्। ततस्तां शिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यम् हनुमन्तम् अभाषत। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरज्ञ यशस्यस्ते बलोदयः। शरैः सुसङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थस्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः। भवत्यावशूरस्य तदा त्वम् उपपादय तदर्थोपहितं वाक्यं प्रश्रितं हेतु संहितं निशम्य हनुमांस्तस्य वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हर्युक्ष प्रवरैर्वृतः यस्ते युधि विजित्यारीं शोकं व्यपनयिष्यति। एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीम् अभ्यवादयत्। ततः स कपिशार्दूलः स्वामी सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठम् अरिष्टम् हरिमर्दनः तुङ्गपद्मकजुष्टाभिर्नीलाभिर्वनराजिभिः सोत्तरीयमिवाम्भोधैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैर्लोचनैरिव धातुभिः तोयौघनिस्वनैर्मन्द्रैः प्राधीतमिव सर्वतः प्रगीतमिव विस्पष्टैर्नानाप्रश्रवणस्वनैः देवदारुभिरत्युच्चैर्ऊर्ध्वबाहुमिव स्थितम् प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानैः शरद्वनैः वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवामर्षाद् घोरैराशिविषोत्तमैः निहारकृतगम्भीरैर्ध्यायन्तमिव गह्वरैः मेघपादनिभैपादैः प्रकान्तमिव सर्वतः जृम्भमाणमिवाकाशे शिखरैरभ्रमालिभिः कूटैश्च बहुधाकीर्णैः शोभितं बहुकन्धरैः तालतालाश्च कर्णैश्च वंशैश्च बहुभिर्वृतं लतावितानैर्वितथैः पुष्पवद्भिरलङ्कृतं नानामृगगणाकीर्णं धातुनिष्यन्दभूषितं बहुप्रश्रवणोपेतं शिलासञ्चयसङ्कटं महर्षि यक्षगन्धर्व किन्नरोरगसेवितं लतापादपसंवादं सिंहाद्युषितकन्दरं व्याघ्रसङ्घसमाकीर्णं स्वादुमूलफलोदकं तमारुरोह हनुमान् पर्वतं प्लवगोत्तमः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्ता रम्येषु गिरिसानुषु सघोषा समशीर्यन्त शिलाश्चूर्णीकृतास्ततः स तमारुह्य शैलेन्द्रं व्यवर्धत महाकविः दक्षिणादुत्तरं पारं प्रार्थयं लवणाम्भसः अधिरुह्य ततो वीरः पर्वतं पवनात्मज ददर्श सागरं भीमं मीनोरगनिषेवितं स मारुत इवाकाशं मारुतस्यात्मसंभवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरादिशं स तदा पीडितस्तेन कपिना पर्वतोत्तमः ररास सहतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पतद्भिरपि च द्रुमैः तस्योर्वेगोन्मथिताः पादपा पुष्पशालिनः निवेतुर्भूतले रुग्ना शक्रायुधहता इव कन्दरोदरसंस्थानां पीडितानां महौजसां सिंहानां निनदो भीमो नभो विन्दन् हि शुश्रुवे श्रस्तव्या विद्धवसना व्याकुलीकृतभूषणाः
विद्याधर्य समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहोरगाः किन्नरोरगन्धर्व यक्षविद्याधरास्तदा पीडितं तं नगवरं त्यक्त्वा गगनमास्थिता स च भूमिधरः श्रीमान् बलिना तेन पीडितः स वृक्षशिखरोदग्रः प्रविवेश रसातलं दशयोजनविस्तारस्त्रिंशद्योजनमुच्छ्रितः धरण्यां समतां यातः स बभूव धराधरः स लिलिङ्घयिषुर्भीमं सलीलं लवणार्णवं कल्लोलास्फालवेलान्तम् उत्पपात नभो हरिः इति श्रीमद् रामायणे सुन्दरकाण्डे 56 सर्गः।